विष्णु सहस्रनाम। ओम वासुदेवो महाविष्णुवर्मनो वासवो वसु बालचंद्रनिभो बालो बालभद्रो बालाधिप बलिबंधन कृदेद्वा वरेण्यो वेदवती कवि वेदकर्ता वेदरूपो वेद्यो वेद परिलुप्तता वेदांग वेत्ता वेदेशो बालधरो बलार्दन अविकारो वरेश्च वरुणो वरुणाधिपः वीरः च बृहद्वीरो वन्दति परमेश्वर आत्मा च परमात्मा च प्रत्यगात्मा च विद्यपरः पद्मनाभ पद्मनिधि पद्महस्तो गदाधर परमः परमभूतश्च पुरुषोत्तम ईश्वर पद्मजंग पुंडरीक पद्ममालाधर प्रिय पद्माक्ष पद्मगर्भस्य पर्जन्य पद्मसंसिता अपारा परमार्थश्च पराण च परः प्रभु पंडितः पंडितश्च पवित्रः पापमर्दकः शुद्ध प्रकाशरूपश्च पवित्रः परिरक्षकः पिपाशावर्जितः पाद्य पुरुषः प्रकृतिस्थता प्रधानं पृथ्वी पद्यं पद्मनाभं प्रियं प्रदा सर्वेश्व सर्वसः सर्वग्रह सर्वविदितः सर्वदः सुरः सर्वस्य जगतो धाम सर्वदर्शी च सर्वभूत सर्वानुग्रह कृदेव सर्वभूत हृदय हि स्थिता सर्वपूज्यस्य सर्वाध्या सर्वदेवो नमस्कृता सर्वस्थ जगतो मूलं सकलो निष्कलो नर सर्वगोप्ता सर्वनिष्ठ सर्वकारणकरणं सर्वध्ये सर्वमित्र सर्वदेव स्वरूपृथा सर्वाध्यक्ष सुराध्यक्ष सुरासुर नमस्कृतं दुष्टानां चाक्षुराणां च सर्वदा घातकौन्तकः सत्यपालश्च सन्नाभा सिद्धेश सिद्धवन्दितः सिद्धसाध्य सिद्धसिद्धि साध्यसिद्धो सिद्धसिद्धि हृदयेश्वर शरणं जगतश्चैव श्रेयश्चैवस्थैवमच सुभकृच्छोभनं सौभ्यं तत्सत्य सत्यपराक्रम सत्यस्य सत्यकल्प सत्यविद सत्यदस्तता धर्मो च धर्मी च कर्मी च सर्वकर्म विवर्जिता कर्मकर्ता च कर्मैव च क्रियाकार्य तथैव च श्रीपति निर्पति श्रीमानं सर्वस्य परिरूपजित पतिरूर्जित सेव सदेवानां पतिश्चैव वृषीणानां पतिरिष्ठता पतिहिरण्यगर्भस्य त्रिपुरान्तपतिस्तथा पशूनां च पतिः पायो पशूनां पतिरेव च पतिराखण्डल्यस्यैव वरुणस्य पतिस्तथा वनस्पतीनां च पतिरनिलस्य पतिस्तथा अनलस्य पतिश्चैव यमस्य पतिरेव च कुबेरस्य पतिश्चैव नक्षत्राणां पतिस्तथा औषधीनां पतिश्चैव वृक्षाणां च पतिस्तथा नागानां पतिरकस्य दक्षस्य पतिरेव च सूर्यस्य पतिश्चैव नृपाणां च पतिस्तथा गन्धर्वाणां पतिश्चैव असुराणां पतिरुक्तं पर्वतानां पतिश्चैव निम्नगानां पतिस्तथा सुराणां च पतिश्रेष्ठ कपिलस्य पतिस्तथा लतानां च पतिश्चैव विरुद्धात् च पतिस्तथा मुनीनां च पतिश्चैव सूर्यस्य पतिरुत्तम पतिश्चन्द्रमस्य श्रेष्ठं शुक्रस्य पतिरेव च ग्रहाणां च पतिश्चैव राक्षसानां पतिस्तथा किन्नराणां पतिश्चैव द्विजाणां पतिरुतं सरितां च पतिश्चैव समुद्राणां पतिस्तथा सरसां च पतिश्चैव भूतानां च पतिस्तथा वेतालां च पतिश्चैव कुष्माण्डानां पतिस्तथा पक्षिणां च पतिश्रेष्ठं पशूनां पतिरेव च महात्मा मंगलो मेयो मंदरो मंदरेश्वरः मेरुमर्तं प्रमाणं च माधवो मलवर्जिता मालाधरो महादेवो महादेवेन पूजिता महाशान्तो महाभागो मधुसूदन एव च महावीर्यो महाप्राणो मार्कण्डेयस्य वंदिता मायात्मा मायया बध्यो माया तु विवर्जिता मुनिस्तो मुनिमैत्रो महानासो महाहनु महाबाहुर्महाहन्दतो मरणेन विवर्जिता महावक्तो महात्मा च महाकायो महोदर महापातो महाग्रीवो महामानी महामन महागतिर्महाकीर्तिमान महारूपो महासुर मधुश्च माधवश्च महादेवो महेश्वर मख्यजो मख्यरूपी च माननीयो महेश्वर महावातो महाभागो महेष्ठ मानुषा मानवाश्च मनुष्यैव मानवा प्रियंकर मृगश्च मृगपूज्य मृगाणां च पतिस्तथा बुद्धश्च पतिश्चैव बृहस्पति पतिस्नश्च शनैश्चैव राहुकेतो पतिस्तथा लक्ष्मणो लक्ष्मणस्यैव लम्बणो पतिस्तथा लतस्तथा नाला
नानालङ्कारसंयुक्तो नानाचन्दनविचर्चिता रसोज्ज्वलद्विक्तो नानापुष्पोपशोभिता रामो रमापतिश्चैव सभार्यः परमेश्वरा रत्नदो रत्नहर्ता च रूपी रूपविवर्जिता महारूपो ग्रहरूपोश्च सौम्यरूपश्चैव च नीलमेघनिभ शुद्ध कालमेघनिभस्तथा धूमवर्ण पीतवर्णो नानारूपो ह्यवर्णः विरूपदश्चैव शुक्लवर्णस्थैव च स्वर्णवर्णो महायोगी यज्ञो यज्ञकृतदेव च सुवर्णवर्णश्चैव सुवर्णाक्षश्चैव च स्वर्णवयवश्चैव स्वर्णमेखला स्वर्णस्थप्रदाता च स्वर्णवेस्थश्चैव च सुवर्णस्य प्रियश्चैव सुवर्णाढ्यस्थैव च सुपर्णी च महापर्णी सुपर्णस्य च कारणं वैनतेयस्थताद्यति आदिरादिकरः शिवः कारणं महतश्चैव प्रधानस्य च कारणं बुद्धीनां कारणं चैव कारणं मनस्तथा कारणं चेतश्चैव अहङ्कारस्य कारणं भूतानां च कारणं तद्वतः कारणं च विभावसो महा आकाशकारणं तद्वत् पृथ्व्याः कारणं परम् अण्डस्य कारणं चैव प्रकृतेः कारणं तथा देहस्य कारणं चैव चक्षुश्चैव कारणं श्रोत्रस्य कारणं तदत्व कारणं च त्वचस्तथा जिह्वाया कारणं चैव प्राणस्थैव च कारणं हस्तयोः कारणं तद्वतः पादयोः कारणं तथा वाचस्य कारणं तद्वतः पायोश्चैव तु कारणम् इन्द्रस्य कारणं चैव कुबेरस्य च कारणं यमस्य कारणं चैव ईशानस्य च कारणं यक्षाणां कारणं चैव रक्षसाणां कारणं तथा परं निप्राणां कारणं श्रेष्ठं धर्मस्यैव तु कारणं जन्तूनां कारणं चैव वसूनां कारणं परम् मनुना कारणं चैव पक्षिणां कारणं परं मुनिना कारणं श्रेष्ठं योगिनां कारणं परं सिद्धानां कारणं चैव यक्षाणां कारणं परं कारणं किन्नराणां च गान्धर्वाणां च कारणं नदानां च कारणं तैव नदीनां कारणं परं कारणं च समुद्राणां वृक्षाणां कारणं तथा कारणं विरुद्धा चैव लोकान् कारणं तथा पातालकारणं चैव देवानां कारणं तथा सर्वाणां कारणं चैव श्रेयस्य कारणं तथा पशूनां कारणं चैव सर्वेषां कारणं तथा देहात्मा चेन्द्रियात्मा च आत्मा बुद्धिस्थैव च मनसश्च तत्त्वैवात्मा चात्मकाहरचेतसः जागृतः स्वपतश्चात्मा महदात्मा परस्तथा प्रधानस्य परमात्मा च आकाशमात्मा हृपा तथा पृथ्व्या परमात्मा च रसात्मा तथैव च गन्धस्य परमात्मा च रूपात्मा परस्तथा शब्दात्मा च वागात्मा स्पर्शात्मा पुरुषतथा श्रोतात्मा च त्वगात्मा च व्यूहात्मा परस्तथा गणात्मा चैव हस्तपात्मा पदात्मता परस्तथा उपस्थित तथैव आत्मा पायवात्मा परमस्तथा इंद्रात्मा चैव ब्रह्मा रुद्र त्वमा च मनुस्तथा दक्ष प्रजापतिरात्मा षष्ठ सत्यात्मा परस्तथा ईशान परमात्मा च रौद्रात्मा मोक्ष विद्यति यत्नश्वाश्च च यत्नश्चमी खड्गी मुरान्तका हेय प्रवर्तनशीलस्य यतिना च हितेरता यतिरूपी च योगी ध्येयो हरिसिति संविन्मेधा च कालस्य ऊष्मवर्णो वर्षामतिस्तथा संवर्तरो मोक्षकरो मोहप्रध्वंसकस्तथा मोहकर्ता च दुष्टनां माण्ड्यो वडवामुख संवर्तः कालकर्ता च गौतम भृगु अंगिरा अत्रि वसिष्ठ पुलस्त्य कुश एव च याज्ञवल्को देवलस्य व्यासश्चैव पराशर सर्मदश्चैव गाङ्गेयो ऋषिकेशो बृहस्पतिः केशवो क्लेशहन्ता च सुकर्णकर्णवर्जिता नारायणो महाभागा प्राणस्य पतिरेव च अपानस्य पतिश्चैव व्यानस्य पतिरेव च उदानस्य पतिश्रेष्ठ समानस्य पतिस्तथा शब्दस्य च पतिश्रेष्ठं स्पर्शस्य पतिरेव च रूपाणां च पतिस्वाद्य खड्गपाणिर्लायुधः चक्रपाणि कुण्डली च श्रीवस्य स्थैव च प्रकृति कौस्तुभग्रीव पीताम्बरस्थधरस्तथा सुमुखो दुर्मुखश्चैव मुखेन तु विवर्जिता अनन्तगोत्ररूपश्च सुखनः
सुक्पोलो विभुर्जिष्णु भ्रजिष्णु श्रेष्ठुधिस्तथा हिरण्यकश्यपिन हर्त हिरण्यकस्याक्ष विमर्दकः निहन्ता पूतनयाश्च भास्करान्त विनाशनः केशनोदलनश्चैव मुष्टिकास्य विमर्दनः कंसदानवभेस्तत् चारुण केशधनुश्च प्रमर्दकः अरिष्टनस्य निहन्तो च अक्रूरप्रिय एव च क्रूररूपस्य अक्रूरप्रियवन्दितः महाभागो महाभगः भगवान् भानुसुतः भगवतः स्वयं उद्धवस्योदस्वस्येषो सुध्यो देवेन विचिन्ततः चक्रधृतचञ्चलश्चैव चलाचल विवर्जितः अहङ्कारोपमस्तिंचतः गगनं पृथ्वी जलं वायुश्च शुद्धतः स्रोतं जिह्वा च घ्राणमेव च वाक्पाणिपादजवनः पायुपस्तथैव च शङ्करश्चैव सर्वस्य छान्दतिः छान्त्रिकिन्नरः भक्तिप्रियश्च भर्ता भक्तिमान् भक्तवर्धनं भक्तस्तुतो भक्तपरा कीर्तितः कीर्तिवर्धनं कीर्तिदीप्ति क्षमाकान्ति कान्तिर्भक्त चैव दयापरा दानन्दाता च कर्ता च देवप्रिय शुचिमान सुखदो मोक्ष कामर्ष्य सहस्रपात सहस्रशीर्ष वैद्यश्च मोक्षद्वारं तथैव च प्रजाद्वारं सहस्रकर एव च शुक्रस्य सुकीर्ति च सुग्रीवकस्तुम्भस्थया प्रद्युम्नाश्च निरुद्धाश्च हयग्रीवस्य शूकर मृतस्य परशुरामस्य प्रह्लादो बलिरेव च शरणस्य चैव नित्यस्य बद्धो मुनि शरीरभृते खरदूषणहन्त च रावणस्य प्रमर्दनः सीतापतिश्च वर्धिष्णुर्भर्तस्य तथैव च कुम्भेन्द्रिनिहन्ता च कुम्भकर्ण प्रमर्दनः नरान्तकश्चैव देवान्तकविनाशनः दुष्टान्सुरहिन्त च सबम्बरिस्तथैव च नरकस्य हिन्त च त्रिशीर्षस्य विनाशनः यमलार्जुनभेदश्च तपोहितकरस्तथा वादित्रं चैव वाद्यं च बुद्धिस्तैव वरप्रदं सारः सारप्रियः कालहन्त्रिनिकृन्तनः अगस्त्यो देवलश्चैव नारदप्रियः प्राणोपानस्तथा व्यानोज्रजः सत्त्वं तमासरम् उदानश्च समानश्च भेजसं च भृशक् तथा कूटस्थः स्वक्षरूपश्च सर्ववेदविवर्जितः चक्षुरिन्द्रियहीनश्च वागीन्द्रियविवर्जितः हस्तेन्द्रियविहीनश्च पादाभ्यः च विवर्जितः पायुस्थविहीनश्च महातापविवर्जितः प्रबोधनेन विहीनश्च बुद्ध्या च विवर्जितः चेतसा विगतश्चैव प्राणेन च विवर्जितः अपानेन विहीनश्च व्यानेन च विवर्जितः उदानेन विहीनश्च समानेन विवर्जितः आकाशेन विहीनश्च वायुना परिवर्जितः अग्निना च विहीनश्च उदकेन विवर्जितः पृथ्व्यां च विहीनश्च शब्देन च विवर्जितः स्पर्शेन च विहीनश्च सर्वरूप विवर्जितः रागेन विगतश्चैव अघेन परिवर्जितः शोकेन रतिश्चैव वचसा परिवर्जितः रजो विवर्धश्चैव विकारो षड्भिरेव च कामेन विवर्जितश्चैव क्रोधेन परिवर्जितः लोभेन विगतश्चैव दम्भेन च विवर्जितः सूक्ष्मश्चैव सुसूक्ष्मश्च स्थूलस्तथा विशारदो बालाध्याक्ष सर्वस्य क्षोभकस्तथा प्रकृते क्षोभकश्चैव महता क्षोभकस्तथा भूतानां क्षोभकश्चैव बुद्धेन क्षोभकस्तथा इन्द्रियाणां क्षोभकश्च विषयो क्षोभकस्तथा ब्रह्माणां क्षोभकश्चैव रुद्रस्य क्षोभकस्तथा अगम्यश्च क्षुरादेश्च श्रोत्रागमस्थैव च तत्त्वचा न गम्य कुर्मस्य जिह्वाग्रहस्थैव च घ्राणेन्द्रियगम्य च वाचा ग्रहस्थैव च अगमश्चैव पाणिभ्यां पादगभस्थैव च अग्राहो मनश्चैव बुद्ध्याो ग्राहो हन्दिस्तथा अहं बुद्ध्यो च ग्रहश्चेतसश्च ग्राहम् एव च शङ्खपाणिश्च व्ययश्च गदापाणिश्चैव च साङ्खपाणि कृष्णश्च ज्ञानमूर्तिः परं तपः तपस्वी ज्ञानगम्यो हि ज्ञानी विदेव च ज्ञेयश्च ज्ञेयहीनश्च ज्ञाप्तिज्ञानरूपकः भावो भव्यो भावकारो भावनो भवनाशनः गोविन्दो गोपतिर्गोपः सर्वगोपी सुखप्रदम् गोपालो गोगतिश्चैव गोमती
गोमतिर्गोधरस्तथा उपेन्द्रश्च निहर्षिः शौरिश्चैव जनार्दनः अरण्यो बृहद् भानुर्बृहद्दीप्तिस्तथैव च दामोदरस्त्रीकालस्य कालज्ञ कालवर्जितः त्रिसन्ध्यो द्वापरं त्रेतं प्रजाद्वारं त्रिवक्रं विक्रमोदण्ड हस्तश्चैव हेयदण्डैके दण्डकः सामभेदस्थोपाय सामरूपी च सामगः सामवेदो ह्यर्थवर्ष सुकृतः सुतरूपणः अथर्ववेदविवश्चैव ह्यथर्वाश्चार्य एव च ऋग्रूपी चैव ऋग्देव ऋग्वेदेषु प्रतिष्ठितः यजुर्वेदो यजुर्वेदविदेकपातः बहुपाच सुपाश्चैव तथैव च सहस्रपातः चतुष्पातश्च द्विपाचश्चैव स्मृतितन्यो यमो बलि सन्न्यासीश्चैव सन्न्यासचतुरास्त्रम् एव च ब्रह्मचारी गृहस्थ वानप्रस्थ भिक्षुकः ब्राह्मण्य क्षत्रियो वैश्य शूद्रो वर्णस्थैव च शीलदः शीलसम्पन्नो दुःशीलपरिवर्जितः मोक्षाध्यात्म समिष्टः स्तुतिः श्रोता च पूजितः पूज्यो वाक्करणं चैव वाच्यो चैव तु वाचकः वेत्ता व्याकरणं चैव वाक्यं चैव च वाक्यवितः वाक्यगम्य तीर्थवासी तीर्थस्थी च तीर्थवितः तीर्थादिभूत सांख्यस्य निरुक्तत्वधीतैव च प्रवणेन च प्रमाणेन प्रवर्धितः प्रणवेन च लक्ष्यो वै गायत्री च गदाधरः सालग्राम निवासिनी च सालग्रामस्थैव च जलसायी योगसायी शेषसायी कुशेशयः महिर्भर्ता च कार्य च कारणं पृथ्वीधरः प्रजापति शाश्वतैव काम्यं कामयिता विराटः सम्राटः पुरुषः तथैव स्वर्गो रथः सारथी बलं धनी धनप्रदो धन्यो यादवान् हिते रतः अर्जुनस्य पृथश्चैव अर्जुनो भीम एव च पराक्रमः दुर्विशः सर्वस्त्राविशारदः सारवस्त्रो महाभीष्मः परिजातः हस्तथा अमृतस्य प्रदाता च क्षीरोदस्य क्षीरमेव च इन्द्रात्मजस्थ्यस्य गोप्ता गोवर्धनस्थस्तथा कंसस्य नाशनस्तद्विप्तस्थो हस्तिनाशनासनः शिपिविष्टः प्रसन्नश्च सर्वलोकानिर्नाशनः मुद्राकरश्चैव सर्वमुद्रविवर्जितः देहिस्थश्चैव देहस्य च नियामकः श्रोता श्रोत्रियेन्द्रियः च श्रोत्रियस्य श्रवणः तथा त्वक्तिस्थतश्च स्पर्शेन च स्पर्शन तथा रूपद्रष्टा च चक्षुस्थयो नियंता चक्षुषस्तथा दृश्यं चैव जिह्वास्ततो रसज्ञस्य नियामकः घ्राणस्थो घ्राणगृहेन्द्रियामकः वाक्यस्थो वाक्य च वक्त्यो वचनं वाड्नियामकः प्राणिस्थ च शिल्पकृच्छपो हस्तयो च नियामकः पदस्थैव च हन्ता च गन्तव्यगमनं तथा नियन्ता पादयोश्चैव पाद्यभाग च विसर्गकृतः नियंता च ह्युपस्थश्च सुखं तथा उपस्थित नियंता च तदानन्दकरश्च शत्रुघ्न कार्तवीर्य दत्तात्रेयस्थैव च अलर्कस्य हितश्चैव कार्तवीर्यनिकृन्तनः कालनेमिर्महानेमिर्मेघो मेघपतिस्तथा अन्नप्रदोन्नरूपी च हान्नदोप्रदन्नप्रवर्तकः धूमकृदूमरूपश्च देवकीपुत्र उत्तमः देववाक्यनन्दनो नन्दनो रोहिणीप्रिय एव च वासुदेवप्रियश्चैव वासुदेवसुतस्तथा दुन्दुभिर्हासरूपश्च पुष्पहासस्थैव च अट्टहासप्रियश्चैव सर्वाध्यक्षः क्षरोदरः अच्युतश्चैव सत्याश्च प्रियो वरः रुक्मिण्याश्च पतिश्चैव रुक्मिण्या वल्लभस्तथा गोपीनां वल्लभाश्चैव पुण्यश्लोकश्च विस्तृतः कपिर्यमो गुह्यमकुलस्य बुद्धस्तया राहुकेतु ग्राहो गजेन्द्रमुखमेखलः ग्राहस्य विन्त च ग्रामीणरक्षकस्तथा कन्नरैव चैव सिद्धस्य छन्द स्वच्छन्द एव च विश्वरूपो विशालाक्षो दैत्यसूर्यम् एव च अनन्तरूपो भूतस्यो देवदानं संस्थितः सुषुप्तिश्च स्थानं स्थानान्तः एव च जगतस्थश्चैव जगर्ता
स्थानं जगरित तथा स्वप्नस्थ्य स्वप्नस्थान स्वप्नस्थैव च जाग्रस्वप्न सुषुप्तश्चैव विहीनो चैव चतुर्थकः विज्ञानं वेद्यरूपो च जीवो जीवित तथा भुवनाधिपतिश्चैव भुवनानां नियामकः पातालवासी पातालं सर्वज्वरविनाशनः परमानन्दरूपी च धर्माणां च प्रवर्तकः सुलभो दुर्लभश्चैव प्राणायामपरस्तथा प्रत्याहारो धारकश्च प्रत्याहारकरस्तथा प्रभाकान्तिस्तथा हर्षिशुद्ध स्पष्टिसन्निभः आग्रहश्चैव गौरश्चैव शुचिरभीष्टतुतः वष्टकारो वडसः वष्टः स्वधा स्वाता रतिस्तथा भक्ता नन्दनीयता भोक्ता भोक्ता बोद्धा भाविता तथा ज्ञानात्मा चैव देहात्मा भू मा सर्वेश्वरस्वरः नदी च नन्दिसो भारतस्थरुणासनः चक्र श्रीपतिश्चैव निप्राणचक्रवर्ती नाम ईशश्च सर्वदेवानां द्वारिका संस्थितः पुष्कराध्यक्ष पुष्करद्वीप एव च भरतो जनको जन्य सर्वकारविवर्जितः निराकारो निर्मितो निरान्तको निराश्रय इति नामसहस्रं ते विशुद्धोज्ज कीर्तितमः देवस्य विष्णोश्रीशस्य सर्वपापविनाशनं पठनं द्विजस्य विष्णुतत्त्वक्षत्रियो जयमात्मनुयातः वैश्यो धनं सुखं शूद्रो विष्णुभक्तिसमन्वितः। सब्सक्राइब।